मे च मेधादीयताम्। हे विभो आनंद सिंधु मे च मेधादीयताम्। चंचलानि चेन्द्रियाणि मानसं मे पूयताम्। चंचलानि चेन्द्रियाणि मानसं मे पूयताम्। शरणं याचे तावकोऽहं सेवको अनुगीयताम्। शरणं याचे तावकोऽहं सेवको अनुगीयताम्। हे विभो आनंद सिंधु मे च मेधादीयताम्। हे विभो आनंद सिंधु मे च मेधादीयताम्। तं तेजसं च भारते चेद्रीयताम्। हे दयामय अय्यनादे प्रार्थना मम श्रूयताम्। हे दयामय अय्यनादे प्रार्थना मम श्रूयताम्। हे विभो आनंद सिंधु मे च मेधादीयताम्। हे विभो आनंद सिंधु मे च मेधादीयताम्। भो आनंद सिंधु मे च मेधादीयताम्। भारतमस्माकं देशः वयं सर्वे भारतवासिनः स्वः स्वदेशः अस्मभ्यं प्राणेभ्योऽपि प्रियतरः देशस्य कल्याणाय वयं दृढ निश्चयेन कठिन परिश्रमं करिष्यामः। देशस्य समृद्धौ अस्माकं सुखं निहितम् अस्ति। वयं प्रतिज्ञा कुर्मः यत् स्वमातापितरौ गुरूणां वृषणां च समानं करिष्यामः। तथा च देशस्य प्रतिष्ठायै स्वाधीनतायै च वयं निज सर्वस्वं सदैव तत्परः भविष्यामः। देशवासिनश्च प्रति अनुशासनेन स्वकर्तव्यपालनं करिष्यामः। जय हिंद। भारत माता की भारत माता की भारत माता की जय जवान जय किसान जय किसान। जय जवान जय किसान जय किसान। जय जवान जय किसान जय किसान। आदरणीय मुख्याध्यापक महोदय, अध्यापका, अध्यापिका च मम समक्ष उपविष्टा भ्रातरः भगिन्यश्च अहं राजकीय उत्कृष्ट उच्चतर विद्यालयस्य प्रातःकालीन सभायां भवतां भवतीनां हार्दिकं स्वागतं करोमि। इदानीम् अहं दिनस्य सुविचारः आह्वयामि। नवम कक्षायाः छात्रः सर्गम्। नमस्कारः। अद्य दिनस्य सुविचारः यावत् भवान् आत्मीन न विश्वसिति तावत् भगवतीं विश्वासं न कर्तुं शक्नोमि। अर्थात जब तक आप खुद पर विश्वास नहीं करते तब तक आप भगवान पर भी विश्वास नहीं कर सकते हैं। धन्यवाद। इदानीम् अहं सूक्ष्मं वक्तव्याय आह्वयामि दशम कक्षायाः छात्रा शिल्पा। सुप्रभातं। मम अद्य दिनस्य सूक्ष्मं वक्तव्यायः संस्कृतभाषायाः। संस्कृतभाषा अस्माकं प्राणभूता भाषा अस्ति। संस्कृतभाषायाः महत्त्वविज्ञाय सर्वे एषाः भाषा पठित्वा सर्वत्र च प्रसार करणीयः। धन्यवादः। इदानीम् अहं समाजज्ञानाय आह्वयामि दशम कक्षायाः छात्रा तमन्ना। सूर्यः कस्यां दिशायाम् उदेति? सूर्यः कस्यां दिशायाम् उदेति? महान् गणितज्ञ ज्योतिर्विद कः अस्ति? संस्कृतदिवसः भक्त्या आचर्तिः। जम्मू-कश्मीर प्रदेशे विधानसभा निर्वाचनस्य प्रथमस्य चरणस्य नामाङ्कन प्रक्रिया समारब्धा। प्रधान सचिवः प्रमोद कुमार मिश्रा एतस्य निर्माणाय सौत्यपेयानां विषये समीक्षा विहितवान् इति वार्ता। विद्या कललता इव सर्वकार्यसाधिका अस्ति। विद्या माता इव रक्षति पिता अस्ति।
विद्या या जीवं तृप्तिर्भवति विद्या अमृतम् अस्ति विद्या च दाति विनयं विनयाद्यादि पात्रत्वा धनम् आप्नोति धनात् धर्मः तत् सुखम् विद्या विहीनः नरः पशुतुल्य भवति विद्या यशं ददाति ईदृशा नराः जीवने असमाना नराः पशवः इव ते किमपि कार्यं कर्तुं न शक्नुवन्ति सुविद्या विनयशील नराः अन्य एव मानवः जगत्पूज्य भवति अतएव विद्या प्रयत्नो गृहीतव्यं राजा अपि तम् अपहर्तुं न शक्नोति इदं धनं व्यर्थे कृते तुं निचरणस्य प्रक्रिया विद्या इत्युक्ते विद्यावन्तः जनाः विद्वांसः कथ्यते विद्या ददाति ज्ञानेन बुद्धिः निर्मला भवति विद्या मनुष्येभ्यः चरित्र ददाति इति विद्याबलेन रचना विविधानि आविष्काराणि कर्तुं सहायकरं भवति यद् विद्या नास्ति सः निरुक्तो अपि अन्धः एव विद्यैव कृते धनं च ददाति संस्कृत भाषा अस्माकं देशस्य प्राचीनतम भाषा अस्ति संस्कृत भाषा भारतीय उपमहाद्वीपस्य भाषा अस्ति संस्कृत एक हिंदी आर्य भाषा अस्ति अत्र न कोऽपि संशयः संस्कृत भाषा विश्वस्य संस्कृतस्य महत्त्वविषये तथाश्च विश्वस्य कल्याण एतादृश भवान् संस्कृत भाषायां सम्भवन् अयं निजं परो वेति गणना लघु चेतसाम् अयं निजं परो वेति गणना लघु चेतसाम् उदार चरितानां तु वसुधैव कुटुंबकम् अर्थात यह अपना है यह पराया है ऐसी सोच छोटे हृदय वालों की होती है उदार हृदय वालों लोगों के लिए तो पूरी पृथ्वी ही परिवार है अन्यदि अपि उक्तम अभिवादनशीलस्य नित्यमेव वृद्धोपसेविनः अभिवादनशीलस्य नित्यमेव वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम् अर्थात हमें हमेशा नमस्कार करने वालों वृद्धों की सेवा करने वालों की हमेशा 4 चीजें बढ़ती है आयु विद्या यश और बल अनेन प्रकारेण संस्कृत भाषायां महत्व उल्लेखनीयानि भाषा इयम् अनेकाशां भाषाणां जननी मता प्राचीनयो ज्ञान विज्ञानयो निधि अस्या सुरक्षितः संस्कृतस्य महत्वविषये केनपि कथितं भारतस्य प्रतिष्ठे द्वे संस्कृतम संस्कृति तथा अर्थात भारत की 2 ही प्रतिष्ठाएं हैं संस्कृत और संस्कृति सर्वे प्राचीन ग्रंथा चत्वारो वेदाश्च रामायण महाभारत पुराणी इत्यादि संस्कृत भाषा में सन्ति संस्कृत भाषा भारत राष्ट्रीय भाषा एकता आधार अस्ति संस्कृत भाषा यत् स्वरूप अद्य प्राप्यते तत्ते अद्यतः सर्वपूर्वम् अपि आसीत् वैज्ञानिका कथयन्ति यत् संस्कृतमेव संगणकस्य कृते सर्वोत्तम भाषा अस्या वाङ्मये वैदिक पुराणे चिकित्सा शास्त्रे च दास आदिना विश्व प्रसिद्ध कवीनां संस्कृत काव्य सौंदर्यम् अनुपमम् इति जगति प्रसिद्धं कौटिल्य रचितम् अर्थशास्त्रं जगति प्रसिद्धम् अस्ति गणित शास्त्रे शून्यस्य प्रतिपादनं सर्वप्रथम आरम्भ चिकित्सा शास्त्राचरक सुश्रुतो योगदान विश्व प्रसिद्धं संस्कृते यानि अन्यानि भाषाया केवल धार्मिक साहित्यं वर्तते एषा धारणा समीचीना नास्ति संस्कृत ग्रंथेषु मानव जीवनाय विविधा विषया समाविष्टा सन्ति मानवानां जीवन पद्धति च वर्णिता सन्ति अतः संस्कृत भाषाया संक्षार्थं ते एतास्मा भक्तिनां सस्वगिरा वाणी विरमन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु नमस्कार परम आदरणीय मुख्याध्यापक महोदय अध्यापक अध्यापिका तथा भागिनी च अहं वीरेन्द्र अष्टमी कक्षा छात्रः अस्ति अहम् अद्य संस्कृत भाषा संस्कृत भाषा विश्वस्य सविषु भाषासु प्राचीनतम सर्वोत्तम साहित्य सेक्तम जस्ति संस्कृतं परिशुद्ध व्याकरणं संबोधिनो प्राचीन समय
तस्य प्राणभूता भाषा अस्ति। चत्वारो वेदा रामायण भगवद्गीता इत्यादि ग्रन्थाः संस्कृत भाषायाम् एव विरचितानि। प्राचीन काले सर्वे जनाः संस्कृत भाषाम् एव वदन्ति। अद्य युगे जनाः संस्कृत भाषा भाषणे संकोचम् अनुभवन्ति। अतः अस्माभिः एतत् न कर्तव्यम्। अस्माकं व्यवहारे अस्ति। भारतीय गौरव रक्षणाय एतस्य प्रसारश्च सर्वे कर्तव्यः। संस्कृत भाषा यत् स्वरूपम् अद्य प्राप्यते तदेव अद्यतः सहस्रवर्षपूर्वम् अपि आसीत्। संस्कृत भाषायाः स्वरूपं पूर्णरूपेण वैज्ञानिक अस्ति। अस्य व्याकरण पूर्णतः तर्कसमसुनिश्चितः च अस्ति। संस्कृत भाषा सर्वे जनाः आर्याणां सुलभानां शोभनां करिष्यामि च संस्कृत भाषा वाणी अस्ति। संस्कृत भाषायाः संरक्षणाय संस्कृत पठनं प्रचरणं च अवश्यं करणीयम्। गणित, ज्योतिष, भाषाशास्त्र, अर्थशास्त्र, राजनीतिशास्त्र, छन्दशास्त्र, ज्ञान विज्ञान तत्त्वजातम् अस्यमेव संस्कृत भाषायाः समुपलभ्यते। अनेन संस्कृत भाषायाः विपुल गौरवं स्वमेव सिद्ध्यति। संस्कृतं भारतस्य विश्वस्य च प्रान्तभाषा अस्ति। सा भाषा यस्यां यतः लिख्यते तदेव पठ्यते। संस्कृत भाषा न केवल उच्चारणे सर्वोत्कृष्टः अपितु मधुरतया च। अतः एव उच्यते संस्कृत प्रसिद्धा। संस्कृते पदे ललित्य संस्कृत च अर्थगौरवम्। संस्कृते सकलं ज्ञानं संस्कृते किं न विद्यते। अर्थात संस्कृत में ही शब्दों का सौंदर्य है, संस्कृत में ही अर्थ की गरिमा है, संस्कृत में ही ज्ञान है, संस्कृत में ज्ञान नहीं है। धन्यवाद।
10 मिनट